सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। पञ्चमः श्लोकः। एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तम्। पदच्छेदः। एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिताः वनिताः च दत्त्वा तावन्ति अदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तम्। अन्वयः। अथ सः भवत्प्रणुन्नः रुद्रम् एकादशाह्वयतया विभिन्नरूपं च विधाय तस्मै दयिताः वनिताः च दत्त्वा तावन्ति पदानि च अदत्त सादरं तं प्रजाविरचनाय प्राह च। अथ रुद्रम् उद्दिश्य ब्रह्मकर्तृकं नाम स्थान वनितादि दानं वर्णयति। अथ रुद्रस्य प्रार्थनानन्तरं मे नामानि पदानि च कुरु इति रुद्रस्य प्रार्थनानन्तरं सः ब्रह्मा भवत्प्रणुन्नः सन् भवता प्रणुन्नः हृदि स्थितेन ईश्वरेण प्रेरितः भगवता विष्णुना अत्यर्थं प्रेरितः सन्। नुद प्रेरणे इत्यस्मात् क्त प्रत्ययान्त शब्दः। प्रणुन्नः भवत्प्रणुन्नः सः कमलभूः रुद्रं विभिन्नरूपं च विधाय कथम् एकादशाह्वयतया एकादश आह्वयाः यस्य सः एकादशाह्वयः तस्य भावः तया एकादशाह्वयतया आह्वयः नाम आह्वय आख्या आह्वा अभिधान नामधेय नामनि संज्ञा अभिख्या गोत्र प्रादुस् इति कोशे नामानि एकादश नामतया। तानि नामानि कानि? मनुः मन्युः महिनसः महादेवः इत्यपि पाठभेदः। महान् शिवः ऋतध्वजः उग्ररेताः उरुरेताः इत्यपि पाठभेदः। भवः कालः वामदेवः धृतव्रतः इत्येवम् एकादश नामरूपेण। मनुर्महिनसो महान् शिव ऋतुध्वजः उग्ररेता भवः कालो वामदेवो धृतव्रतः इति भागवते। एवं विभिन्नरूपं च विधाय विभिन्नानि रूपाणि यस्य तम् एकादशाह्वयतया विभिन्नरूपं च विधाय कृत्वा एतेन वस्तुतः रुद्रस्य ऐक्यमेव इति सूचितम्। नामानि भिन्नानि। पश्चात् तस्मै दयिताः वनिताः च दत्त्वा दयिताः प्रियतमाः वनिताः च स्त्रियः अनुरक्ता स्त्री वनिता इति कोशे। ताः वनिताः रुद्राण्यः काः? धीः वृत्तिः उशना रशना इत्यपि पाठभेदः। उमा नियुत् सर्पिः इडा अम्बिका इरावती सुधा दीक्षा इत्येवम् एकादश वनिताः। धीर्वृत्तिरुशनो मा च नियुस्सर्पिरिलाम्बिका इरावती सुधा दीक्षा रुद्राण्यो रुद्र ते स्त्रियः इति भागवते। वनिताः च दत्त्वा तावन्ति पदानि च तावन्ति एकादश पदानि च अदत्त स्थानानि च दत्तवान् प्रत्येकं स्थानमपि दत्तवान्। कुत्र? हृत् इन्द्रियाणि असुः व्योम वायुः अग्निः जलं मही सूर्यः चन्द्रः तपः इत्येवम् एकादश स्थानानि च।
हृदिन्द्रियाण्यसुर्व्योम वायुरग्निर्जलं मही सूर्यश्चन्द्रस्तपश्चैव स्थानान्यग्रे कृतानि मे इति भागवते। अदत्त दत्तवान् डुदान्य दाने इत्यस्मात् लङ्लकारे आत्मनेपदे प्रथमपुरुष एकवचनम्। अथ सादरं तं सादरं सम्मानसहितं सादरं क्रियाविशेषणम् आदरपूर्वकं तं रुद्रं नामादिभेदात् अनेकत्व प्रतिभाने अपि परमार्थतः एकरूपं तं रुद्रं प्रजाविरचनाय प्राह च। प्रजानां विरचनाय निर्माणाय प्रजासृष्ट्यै स्वभार्यासु धीर्वृत्यादिषु सुतान् पुत्रान् उत्पादयितुं प्राह च। न्ययुङ्क्त च उक्तवान् च चकारः समुच्चये। भवत्प्रणुत्तः हृदि स्थितेन ईश्वरेण प्रेरितः विधिः तं रुद्रं प्रजाविरचनाय भार्यासु पुत्रान् उत्पादयितुं सादरं सम्मानसहितं प्राह। गृहाणेतानि नामानि स्थानानि च सयोषणः एभिः सृज प्रजा बह्वीः प्रजानामसि यत्पतिः। एतानि नामानि स्थानानि च गृहाण सयोषणः त्वम् एभिः वनिताभिः सह बह्वीः प्रजाः सृज इति भागवते। अथ ब्रह्मा भगवता विष्णुना प्रेरितः सन् मन्युः महादेवः महान् शिवः ऋतध्वजः उरुरेताः भवः कालः कामदेवः धृतव्रतः इत्येवं रुद्रस्य 11 भेदान् प्रकल्प्य 11 नामानि तथा तस्मै धीः वृत्तिः उशना उमा नियुत् सर्पिः इडा अंबिका इरावती सुधा दीक्षा इत्येवं 11 प्रियतमाश्च। एवं हृत् इन्द्रियाणि असुः व्योम वायुः अग्निः जलं मही सूर्यः चन्द्रः तपः इत्येवं 11 स्थानानि च दत्तवान्। अथ आदरेण तं रुद्रं सृष्टिं कर्तुं समाज्ञापयच्च। 11 च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरं तम्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः।